ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु भावकर्मार्थप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पञ्चमे पाठे वयं तत्र सर्वादौ सूत्रं पठितवन्तः सख्युर्यः इति। नाम सख्युः भावः कर्म वा इत्यस्मिन् अर्थे तत्र य इति प्रत्ययः भवति इति तस्य सूत्रस्य अस्माभिः अर्थः तत्र दृष्टः। ततः तत्र दूतवणिभ्याञ्च इति वार्तिकमपि तत्र दृष्टं। तस्य दौत्यं वाणिज्यं दूत्यं वाणिज्यम् इति उभयथापि मतभेदेन रूपद्वयम् अस्माभिः दृष्टं। तदनन्तरं कपिज्ञात्योर्ढक् इति सूत्रम् अस्माभिः पठितं। कपि इति शब्दात् ज्ञाति इति च शब्दात् तस्य भावः तस्य कर्म इत्यस्मिन् अर्थे ढक् इति प्रत्ययः भवति। कापेयं ज्ञातेयम् इति उदाहरणद्वयम् अस्माभिः तत्र साधितं। ततश्च पत्यन्तपुरोहितादिभ्यो यक् इति सूत्रम् अस्माभिः पठितं। पत्यन्तेभ्यः शब्देभ्यः पुरोहितादिगणे पठितेभ्यश्च शब्देभ्यः तत्र यक् इति प्रत्ययः भवति इति कस्मिन् अर्थे भावकर्मार्थे। नाम तस्य भावः तस्य कर्म वा इत्यस्मिन् अर्थे तत्र सैनापत्यं पौरोहित्यम् इति रूपद्वयम् अस्माभिः साधितं। तत्र गणसूत्रमेकं पठितं राजासे इति। तत्र राजन् शब्दः असमासे यकं लभते इति तस्य अर्थः अस्माभिः दृष्टः गणसूत्रस्य। राज्ञः भावः कर्म वा राज्यम् इति तत्र उदाहरणं साधितं। ततश्च समासे तु ब्राह्मणादित्वात् श्ञञ इति तत्र अस्माभिः दृष्टम्। अतः अधिराज्यम् इति रूपं तत्र साधितं। श्ञयः श्ञञ् वर्तते इति कृत्वा ञित् करणात् तत्र स्वरे कश्चन विशेषः भवति इति अपि अस्माभिः तत्र दृष्टं। ततश्च अग्रिमं सूत्रम् अस्माभिः पठितं प्राणभृज्जातिवयोवचनोद्गात्रादिभ्यो युङ् इति। तत्र नाम प्राणिवाचकाः ये शब्दाः प्राणिवाचकजातिशब्दाः ये वर्तन्ते प्राणिजातिवाचकाः ये शब्दाः इत्यर्थः। वयोवाचकाः उद्गात्रादिगणे च पठिताः सन्ति ये शब्दाः तेभ्यः शब्देभ्यः ऐ इति प्रत्ययः भवति इति तस्य अर्थः अस्माभिः तत्र दृष्टः सूत्रस्य। तत्र आश्वम् औष्ट्रं कौमारं कैशोरम् औद्गात्रम् औन्नेत्रं सौष्ठवं तौष्ठवम् इत्यादीनि उदाहरणानि अस्माभिः साधितानि। ततः परं तत्र हायनान्तयुवादिभ्योऽण् इति सूत्रमपि तत्र अस्माभिः पठितं। हायनान्ताः ये शब्दाः युवादिगणे च पठिताः ये शब्दाः तेभ्यः शब्देभ्यः तत्र अण् इति प्रत्ययः भवति इति अस्माभिः तत्र दृष्टं। तत्र द्वैहायनं त्रैहायनं यौवनं स्थाविरम् इत्यादीनि उदाहरणानि चापि तत्र दृष्टानि। किञ्च युवादिगणे पठिताः ये शब्दाः ते शब्दाः अपि अस्माभिः दृष्टाः। ततः श्रोत्रियस्य यलोपश्च इति
वार्तिकमपि किञ्चन अस्माभिः दृष्टं। श्रोत्रियशब्दः यः वर्तते तस्य य इत्यस्य लोपः भवति, अण् इति प्रत्ययश्च भवति। अतः श्रोत्रियस्य भावः कर्म वा इत्यस्मिन् अर्थे श्रौत्रम् इति रूपं तत्र अस्माभिः साधितम्। तत्रोक्तं कुशलचपलनिपुणपिशुनकुतूहलक्षेत्रज्ञाः युवादिषु ब्राह्मणादिषु च पठ्यन्ते। नाम एते ये तत्र शब्दाः वर्तन्ते ते युवादिगणे ब्राह्मणादिगणे चापि पठ्यन्ते इति भावः इति। तेन तत्र रूपद्वयं कौशल्यं कौशलम् इत्येवं रीत्या रूपद्वयं सर्वं सिद्धं भवति इति अपि तत्र अस्माभिः दृष्टम्। ततश्च तत्र इगन्ताच्च लघुपूर्वात् इति सूत्रम् अस्माभिः अग्रिमं पठितं। तत्र सूत्रस्य अर्थः अस्माभिः दृष्टः यत् लघुपूर्वः यः इक् तदन्तात् प्रातिपदिकात् षष्ठ्यन्तात् भावकर्मणोः अण् स्यादित्यर्थः। गुणवचनेन इत्यस्य अयम् अपवादः भवति। नाम इत्यादि सूत्रस्य अयम् अपवादः भवति गुणवचनब्राह्मणादिभ्यः कर्मणि च इति। तत्र शुचेर्भावः कर्म वा शौचं, मुनेर्भावः कर्म वा मौनम् इति उदाहरणद्वयम् अस्माभिः साधितं। तत्र च कथं काव्यम् इति तर्हि तदपि अणि सति तत्र कावम् इति स्यात् खलु इति उक्तं। परन्तु तत्र उक्तं कविशब्दस्य ब्राह्मणादित्वात् श्यञ्। तत्र तु कविशब्दात् श्यञ् प्रत्ययः एव भवति। अतः श्यञ् सति आदिवृद्धिं विधाय इकारलोपं च विधाय काव्यम् इति रूपं सिद्धं भवति इति तत्र अस्माभिः दृष्टम्। ततश्च सूत्रम् अस्माभिः आरब्धं योपधात् गुरूपोत्तमाद् इति। तस्य सूत्रस्य अस्माभिः तावत् पदच्छेदः कृतः। तत्र च सूत्रे किं किम् अनुवर्तते, केषां केषां पदानां तत्र अनुवर्तनं भवति इत्यपि च अस्माभिः तत्र दृष्टम्। अधुना तावत् तस्य सूत्रस्य अर्थः अग्रे अस्माभिः कर्तव्यः वर्तते। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। कविशब्दस्येति ब्राह्मणादित्वात् इत्यनन्तरं श्यञ् इति उपपाद्यमिति शेषः योपधात् इति। नाम केवलः सूत्रारम्भः एव अस्माभिः कृतः। तत्र अनुवृत्तिविचारः, किञ्च तत्र समासविचारश्च अस्माभिः गतपाठे विहितः। एवञ्च अयं तत्र तद्धितेषु ठञ्विधिप्रकरणस्य पञ्चमः पाठः तत्र प्रवृत्तः। अधुना तावत् ठञ्विधिप्रकरणस्य अस्माकं क्रमे तत्र षष्ठः पाठः आरब्धः भवति। सः च षष्ठः पाठः एवं भवति। नाम तस्य षष्ठस्य पाठस्य च आरम्भः अस्माभिः योपधात् इति सूत्रस्य अर्थपठनपूर्वकं क्रियते। व्याख्यात्रा च तस्य अर्थः उच्यमानः वर्तते। कथयति योपधात् गुरूपोत्तमात् प्रातिपदिकात्। नाम तत्र योपधात् इति नाम योपधशब्दस्य अर्थः अस्माभिः दृष्टः एव। यकारः उपधा यस्य सः योपधः। पुनश्च गुरूपोत्तमात् उत्तमशब्दश्च अस्माभिः अणयोरनार्षयोर्गुरूपोत्तमयोः श्यङ्गोत्रे इत्यत्र पठितः इति चापि वयं जानीमः। तत्र त्रयादीनाम् अन्तिमं यद्भवति तत् उत्तमं भवति इति अस्माभिः तत्र पठितम् आसीत्। कथयति योपधात् गुरूपोत्तमात् प्रातिपदिकात् षष्ठ्यन्तात्, तच्च षष्ठ्यन्तम् अपेक्षितं, तादृशात् भावकर्मणोः वञ् इत्यर्थः। भावकर्मार्थे भावे अथवा कर्मणि तत्र कर्मार्थे वा तत्र वञ् इति प्रत्ययः भवति इति अर्थः।
समीचीनं। ततः उदाह्रियते रामणीयकम् इति। अग्रे कथयति रमणीयशब्दाद्वुञ्। विग्रहः कथं रमणीयस्य भावः कर्म वा। रमणीयशब्दात् वुञ्, वुञः अकादेशः भवति। वुञ् ञत् इति कृत्वा आदिवृद्धिः भवति। रामणीय अक यकारोत्तरवर्तिनः अकारस्य लोपः भवति। रामणीय अक रामणीयक। ततः तत्र सुप्रत्ययः तस्य पूर्वरूपं च विधाय रामणीयकम् इति रूपं वयं प्राप्नुमः। ततः तत्र अग्रिमम् उदाहरणं मूले उक्तम् आभिधानीयकम्। व्याख्याता कथयति अभिधानीयशब्दात् वुञ्। अत्र अभिधानीय इति शब्दः भवति, तेन वुञ् प्रत्ययः भवति। अभिधानीयस्य भावः कर्म वा इत्यस्मिन् अर्थे। अकादेशः आदिवृद्धिः अलोपः आभिधानीय अक आभिधानीयक। ततः सुप्रत्ययः तस्य अमादेशे च सति आभिधानीयकम् इति रूपं तत्र सिद्धं भवति इति वयं पश्यन्तः स्मः। प्रयोगद्वयमपि नाम शब्दद्वयमपि रमणीय इति तत्र अभिधानीय इति च तत्र उत्तमवर्णः अपि वर्तते, अन्त्यः किञ्च गुरूपोत्तमता अपि वर्तते। उभयत्रापि तत्र नकारोत्तरवर्ती ईकारः यः वर्तते रमणीय इति शब्दे वा अभिधानीय इति शब्दे वा अन्त्यः यः यकारोत्तरवर्ती अकारः वर्तते तत्समीपस्थः नकारोत्तरवर्ती ईकारोऽपि वर्तते। अतः गुरूपोत्तमत्वमपि शब्दद्वयस्य अत्र वर्तत एव। सम्यक् इति अस्य सूत्रस्य उदाहरणद्वयं भवति। तत्र अस्माभिः अधुना एकं वार्तिकम् अग्रे पठ्यते। तच्च वार्तिकं भवति एवं सहायाद्वा इत्युच्यते। तत्र सहायात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। वा इति अव्ययपदं तत्र भवति। तत्र सहायात् इति विभक्तिनिर्देशः उक्तः। सूत्रार्थं पश्येम किं कथयति। वार्तिकस्य अर्थं पश्येम किं कथयति। कथयति मुञ्ति शेषः कस्मिन् अर्थे भावकर्मार्थे। तर्हि तत्र साहाय्यस्य भावः कर्म वा इत्यस्मिन् अर्थे सहायशब्दात् मुञ् प्रत्ययः विकल्पेन भवति। तर्हि पक्षे कः प्रत्ययः भवति इति चेत् तत्र कथयति पक्षे ब्राह्मणादित्वात् श्ञञ् ब्राह्मणादिगणपठितत्वात् सहायशब्दः ब्राह्मणादिगणे पठितः इति कृत्वा तत्र श्ञञ् इति प्रत्ययः भवति। सम्यक्। अतः तत्र सहाय तत्र श्ञयः पक्षे तु साहाय्यम् इति रूपं भवति। सहाय य आदिवृद्धिः साहाय य तत्र यकारोत्तरवर्तिनः अकारस्य लोपः साहाय्य य साहाय्य ततः सु पूर्वरूपं साहाय्यम् इति रूपं सिद्ध्यति। ऊञः पक्षे तु साहाय्यकम् इति रूपं तत्र भवति। तत्र सहाय इत्यस्मात् ऊञ் भवति, तस्य अकादेशः। ततश्च आदिवृद्धौ अलोपे च सति साहाय्य अक साहाय्यक सु पूर्वरूपं साहाय्यकम् इति रूपं सिद्धं भवति। व्याख्याता तत्र कथयति इदं तु वार्तिकं भाष्ये क्वचिन्मृग्यं। नाम भाष्ये इदं वार्तिकं तु अन्वेषणीयमेव, एतेन अन्वेषणं कृतं स्यात् परन्तु न लब्धम्। अतः वार्तिकमिदं भाष्ये न दृश्यते। एवं खलु। अतः इदम् अस्य तत्र अन्वेषणं कर्तव्यमेव, प्रायः न स्यात् इति अतः एव इदं कथयति। परन्तु नास्तीति सर्वथापि न कथयति। परन्तु साहाय्यं साहाय्यकम् इत्यादयः प्रयोगास्तु
प्रसिद्धाः लोके च श्रूयन्ते। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः तत्र भवति। इदानीं वयम् अग्रिमं सूत्रमत्र पश्यामः। अग्रिमं सूत्रम् अत्र भवति द्वन्द्वमनोज्ञादिभ्यश्च इति अस्ति अत्र अग्रिमं सूत्रं। सम्यक्। तत्र सूत्रे द्वे पदे स्तः द्वन्द्वमनोज्ञादिभ्यः इति एकं पदं भवति। ततश्च च इति पदान्तरं तत्र भवति। तत्र विग्रहः इत्थं क्रियते द्वन्द्वश्च मनोज्ञादिश्च द्वन्द्वमनोज्ञादयः तेभ्यः द्वन्द्वमनोज्ञादिभ्यः इत्येवं रीत्या अत्र विग्रहः क्रियते। तत्र मनोज्ञादि इति शब्दे अपि विग्रहः ज्ञेयः। मनोज्ञ आदिः येषां ते मनोज्ञादयः तेभ्यः मनोज्ञादिभ्यः इत्येवं तत्र विग्रहः क्रियते। ततश्च तत्र अत्र बहुव्रीहिसमासः भवति। द्वितीयं पदं तु उक्तमेव, तद् अव्ययात्मकं भवति। प्रकृते तत्र योपदहात् गुरूपोत्तमात् वुञ् इत्यस्मात् सूत्रात् वुञ् तस्य भावस्त्वतलौ इत्यस्मात् सूत्रात् तस्य भावः गुणवचनब्राह्मणादिभ्यः कर्मणि च इत्यस्मात् कर्मणि प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येते च अधिकाराः अत्र अनुवर्तन्ते। ततः अस्य सूत्रस्य अस्माभिः अर्थः कर्तव्यः वर्तते। मूलं यदि पश्यामः तत्र तु साक्षात् उदाहरणमेव प्रदत्तं वर्तते। व्याख्यात्रा तावत् तत्र अर्थः उच्यमानः वर्तते। कथयति द्वन्द्वात् मनोज्ञादिभ्यश्च षष्ठ्यन्तेभ्यः उञ् इत्यर्थः। नाम द्वन्द्वघटितः यः शब्दः तस्मात् शब्दात् मनोज्ञादिभ्यश्च मनोज्ञादिगणे पठितः यः शब्दः तस्माच्च तत्र उञ् इति प्रत्ययः भवति इति अर्थः। तत्र उदाहरणस्य सिद्धेः पूर्वं वयं मनोज्ञादिगणे तावत् के शब्दाः पठिताः वर्तन्ते इति तेषां शब्दानां सकृत् अत्र एकवारं पाठं कुर्मः। प्रकृतगणे शब्दाः इत्थं सन्ति मनोज्ञ, प्रियरूप, अभिरूप, कल्याण, मेधाविन्, आढ्य, कुलपुत्र, छान्दस, छात्र, श्रोत्रिय, चोर, धूर्त, विश्वदेव, युवन्, कुपुत्र, ग्रामपुत्र, ग्रामकुलाल, ग्रामड, ग्रामषण्ड, ग्रामकुमार, सुकुमार, बहुल, अश्वपुत्र, अमुष्यपुत्र, अमुष्यकुल, सारपुत्र, शतपुत्र इति मनोज्ञादिः एते शब्दाः तत्र मनोज्ञादिगणे पठिताः वर्तन्ते। अधुना उदाहरणं पश्यामः। तत्र कथयति शैष्योपाध्यायिकेति। मूले तत्र द्वन्द्वस्य एकम् उदाहरणं प्रदत्तं वर्तते। शैष्योपाध्यायिका इति। तत्र कथयति शिष्यश्च उपाध्यायश्च इति द्वन्द्वः अस्ति तत्र। इति द्वन्द्वात् उञ् इति कथयति। तर्हि शिष्यश्च उपाध्यायश्च शिष्योपाध्यायौ एवं खलु इतरेतरयोगद्वन्द्वः यदि उक्तः तर्हि तयोः शिष्योपाध्याययोः भावः कर्म वा इत्येवं रीत्या विग्रहः अत्र कर्तव्यः। अतः शिष्योपाध्याय इत्यस्मात् शब्दात् इति द्वन्द्वात् उञ् इति प्रत्ययः भावार्थे कर्मार्थे च। अतः शिष्योपाध्याय उञ् तस्य अकादेशः आदिवृद्धिः शैष्योपाध्याय अक यकारोत्तरवर्जनः अकारस्य लोपः शैष्योपाध्याय अक शैष्योपाध्यायक
तत्र स्त्रीत्वात् टाप् भवति अदन्तत्वात् तत्र अजाद्यतष्टाप् इत्यनेन। अतः शैष्योपाध्यायक आ तदनन्तरं प्रत्ययस्थातकात् पूर्वस्यादिदाप्यसुपः इत्यनेन सूत्रेण इत्वं भवति। शैष्योपाध्यायिक आ मेलनेन शैष्योपाध्यायिका सुप्रत्ययः तस्य हलन्यादिना लोपः भवति। शैष्योपाध्यायिका इति रूपं सिद्धं भवति। तत्र व्याख्याता कथयति स्त्रीत्वं लोकात्। स्त्रीलिङ्गे कुतः इति चेत् लोकात् अत्र स्त्रीत्वं भवति इति। अग्रे कथयति यद्यपि योपधात् इत्येव सिद्ध्यति एवं खलु। यतः शैष्योपाध्याय इति शब्दः योपधः वर्तते एव खलु, तेनैव अत्र उञ् सिद्ध्यति इति। तथापि गौपालपशुपालिका इत्युदाहरणं बोध्यम् इति। वस्तुतः तत्र उदाहरणम् अन्यदपि भवति, इदमेव उदाहरणमिति नास्ति। योपधान्येव अत्र उदाहरणानि भवन्ति इति तु नास्ति। तत्र गोपालश्च पशुपालश्च, गोपालपशुपालौ तयोः भावः कर्म वा गौपालपशुपालिका इति भवति इति भावः। नाम इमानि वस्तुतः उदाहरणानि अत्र भवन्ति इत्यर्थः। समीचीनम्। ततः तत्र अग्रिमं सूत्रम् आरभ्यते। नैव, परन्तु अस्माभिः मनोज्ञादिगणपठितस्य उदाहरणमपि एकं द्रष्टव्यं। तच्च मूले उक्तं। पश्यन्तु, मानोज्ञकं, मनोज्ञ इति शब्दः वर्तते खलु। तर्हि मनोज्ञस्य भावः कर्म वा इति विग्रहे मनोज्ञ इति शब्दात् तत्र उञ् इति प्रत्ययः भवति। अकादेशः आदिवृद्धिः अलोपः। मानोज्ञ मानोज्ञक स्त्रीत्वविवक्षायां टापि सति प्रत्ययस्थातकात् इत्यनेन इत्वे च सति नैव अत्र तथा नास्ति। अत्र तु नपुंसकलिङ्गमेव वर्तते। मानोज्ञक सु अं पूर्वरूपम्, अत्र नपुंसकलिङ्गे एव प्रयोगः साध्यते। मानोज्ञकम् इति रूपं सिद्धं भवति। समीचीनं। ततः तत्र अस्मिन् सूत्रे एतावानेव विशेषः भवति। अधुना अग्रिमं सूत्रम् अत्र पश्यामः। अग्रिमं च सूत्रम् अत्र भवति गोत्रचरणाच्छलाघात्याकारतदवेतेषु इति। तस्य सूत्रस्य पदच्छेदम् आदौ पश्यामः। प्रकृतसूत्रे गोत्रचरणात् इति एकं पदं वर्तते पञ्चम्यन्तं। पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। छ्लाघात्याकारतदवेतेषु इति सप्तम्यन्तं, सप्तमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। उभयत्रापि समासः वर्तते, अतः विग्रहं कुर्मः। तत्र गोत्रञ्च चरणश्च, गोत्रचरणं तस्मात् गोत्रचरणात् इतरेतरयोगद्वन्द्वः क्षन्तव्यः, समाहारद्वन्द्वः अत्र भवति। ततश्च श्लाघः च अत्याकारश्च तदवेतश्च। पुनः वदामि, श्लाघः च अत्याकारश्च तदवेतश्च। श्लाघात्याकारतदवेताः तेषु श्लाघात्याकारतदवेतेषु इतरेतरयोगद्वन्द्वसमासः अत्र भवति। प्रकृतसूत्रं प्रति योपधात् गुरूपोत्तमाद्वुञ् इत्यस्मात् सूत्रात् वुञ् इत्यनुवर्तते। तस्य भावस्त्वतरु इत्यस्मात् सूत्रात् तस्य भावः इति पदद्वयम् अनुवर्तते। गुणवचनब्राह्मणादिभ्यः कर्मणि च इत्यस्मात् सूत्रात् कर्मणि इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येते च अधिकाराः अत्र लभ्यन्ते।
ततः सूत्रस्य अर्थः कर्तव्यः वर्तते। व्याख्यातारं पश्यन्तु। कथयति गोत्रप्रत्ययान्तात् शाखाध्येतृवाचिनश्च। चरणशब्दात् शाखार्थः अत्र गृह्यते किल। गोत्रप्रत्ययान्तात् शाखाध्येतृवाचिनश्च षष्ठ्यन्तात् कीदृशात् षष्ठ्यन्तात् भावकर्मणोः ङि स्यात्। भावकर्मणोः अर्थयोः ङि इति प्रत्ययः भवति इति। श्लाघादिषु विषयेषु इत्यर्थः। श्लाघादयः विषयाः अत्र परिगणिताः। श्लाघः इति विषयः, अत्याकारः इति विषयः, तदवेतः इति विषयश्च। सम्यक्। अग्रे कथयति अपत्याधिकारात् अन्यत्र प्रवराध्यायप्रसिद्धं गोत्रम् इत्युक्तम्। अपत्याधिकारे एव अपत्यं पौत्रप्रभृतिगोत्रम् इति तत्र गोत्रशब्दस्य नाम शास्त्रीयस्य गोत्रशब्दस्य नाम पारिभाषिकं गोत्रत्वं तत्र अपत्याधिकारे एव स्वीक्रियते। ततः बहिः तु प्रवराध्यायप्रसिद्धमेव गोत्रं स्वीक्रियते इति च अस्माभिः पूर्वं पठितम्। अग्रे कथयति श्लाघः इत्यस्य तु भवन्तः अर्थं जानीयुः एव, प्रशंसाविशेषः। अग्रे अत्याकार इति शब्दः मूले पठितः खलु, तद्विषये कथयति अत्याकार इत्यस्य विवरणम् अधिक्षेप इति। मूले उक्तम् अत्याकारोऽधिक्षेपः, तस्य विवरणम् अधिक्षेपः इत्युच्यते। एवं किल। नाम अपमानकरणम् इति भावः। अग्रे तत्र तदवेतशब्दविषये कथयति। व्याख्याता कथयति तदवेत इत्येतद् विवृणोति, तदवेतशब्दस्य विवरणं करोति इति। ततः कथयति तदवेतः ते गोत्रचरणयोः भावकर्मणि प्राप्तः अवगतवान् वा इति। नाम गोत्रचरणयोः, गोत्रवाचकः शाखाध्येतृवाचकश्च यः शब्दः, तयोः भावकर्मणि प्राप्तः, भावकर्मणि इति द्वितीया अस्ति तत्र, भावकर्मणि प्राप्तः यः अथवा तयोः भावकर्मणि अवगतवान् वा भवति यः, सः तदवेतः भवति इति भावः। अवेतः नाम तद् ज्ञातः अथवा प्राप्तः इति अर्थः भवति। तद् व्याख्याता कथयति तच्छब्देन गोत्रचरणयोः भावकर्मणि विवक्षिते इति। ते गोत्रचरणयोः भावकर्मणि इति। तत्र तदवेतः इत्यत्र तयोः अवेतः तदवेतः, तत्र तच्छब्दः वर्तते समासे, एवं खलु। तेन गोत्रचरणयोः भावकर्मणि विवक्षिते एवं खलु। कथयति अग्रे अवपूर्वादिगणः क्षन्तव्यः अवपूर्वात् इणः, नाम अव इति उपसर्गपूर्वात् इणगतौ इति धातोः प्राप्त्यर्थात्, नाम तत्र प्राप्तिः भवति, अव उपसर्गपूर्वकः यः इणधातुः भवति तस्य प्राप्त्यर्थः भवति। प्राप्त्यर्थात् ज्ञानार्थात् वा, ज्ञानार्थत्वमपि तस्य भवति, कर्तरिक्तः कर्त्रर्थे क्तप्रत्ययः तत्र भवति इति भावः। सम्यक्। ते अवेतः, ते नाम भावकर्मणि अवेतः तदवेतः इति विग्रहः इति। एवं रीत्या विग्रहः तदवेतशब्दस्य भवति इति भावः। तदवेतशब्दस्य अर्थः बोध्यमानः वर्तते। द्वितीया इति योगविभागात् समासः द्वितीयाशिदातीतपतितुतात्यस्तप्राप्तापन्नैः इत्यनेन सूत्रेण ते अवेतः, ते इति द्वितीया अस्ति तत्र, अतः तत्र ते अवेतः इत्यनयोः द्वितीया इति योगविभागसामर्थ्यात्, नाम द्वितीयाशिदातीत इत्यादि सूत्रे द्वितीया इति योगविभागं विधाय तदवेत इति समासः उच्यते। द्वितीया तत्पुरुषसमासः
उच्यते इति भावः। सम्यक्। अग्रे कथयति अवगतवान् वा इति। एवं किल, नाम तस्य अवगमनं वा कृतवान् इति, ज्ञातवान् इत्यर्थः। तर्हि ततः अग्रे उच्यते गार्गिकयेति। उदाहरणम् इदानीम् अग्रे वक्ष्यति अत्र। तत्र मूले पश्यन्तु, गार्गिकया श्लाघते इति कथयति व्याख्याता। गार्ग्यशब्दात् ऊञ् प्रत्ययः भवति, आपत्यस्य च इति यलोपे, एवं खलु। गार्ग्य उ, गार्ग्य अ, एवं किल। तत्र सूत्रार्थः दृष्टः एव खलु अस्माभिः। गोत्रप्रत्ययान्तात् शाखाध्येतृवाचिनश्च शाखाध्येतृवाचिनश्च षष्ठ्यान्तात् भावकर्मणोः वै स्यात् इति तत्र अर्थः कृतः। एषु अर्थेषु गम्यमानेषु केषु? श्लाघः, अत्याकारः, अपि च तदवेतः, एवं खलु। अस्तु, तर्हि वै का स्थितिः जाता? गार्ग्य इति शब्दः गोत्रान्तः, अतः ततः वै इति भवति। गार्ग्य उ, गार्ग्य अक, ततः आपत्यस्य च तद्धितेनाति इत्यनेन यलोपः। गार्ग्य इत्यत्र यः विद्यमानः य इति वर्तस्य लोपः भवति। यस्य इति अकारलोपः, यस्य इत्यनेन अकारस्य लोपः भवति। लोकात् स्त्रीत्वे टापि, अकारस्यापि लोपः जातः, तर्हि किम् अवशिष्टं? गार्ग अक, एवं खलु। एवं किल, गार्ग अक। पुनः अत्र गार्ग, नाम तत्र वस्तु गार्ग्य इति शब्दः खलु, ततः अक इति आगतः। सत्यं सत्यं। गार्ग्य इत्यत्र य इत्यस्य लोपः यदि जातः तर्हि गार्ग इति खलु अवशिष्यते। गार्ग अक, गार्गक इति सिद्ध्यति। तदेव कथयति अग्रे। इत्यकारलोपे लोकात् स्त्रीत्वे, नाम स्त्रीत्वं तु अस्य लोकादेव ग्राह्यं भवति। टापि नाम टाप् प्रत्ययः भवति। टापि सति प्रत्यस्थात् कात् इति इत्वे गार्गिका शब्दः। प्रत्यस्थात् पूर्वस्यादिदाप्यसुपः इत्यनेन इत्वं भवति। गार्गिका, गार्गिकया श्लाघते इति। गार्गिका का? गर्गस्य, गार्ग्यस्य तत्र पूर्वमुक्तं खलु, गार्ग्यत्वेन विकथते इत्यर्थः। मूले कथयन्नस्ति खलु, विकथते। विकथते अर्थात् श्लाघं करोति इति अर्थः। नाम गर्गगोत्रे एषः सम्भूतः इति कारणेन प्रशंसां प्राप्नोति इति। अतः गार्गिकया श्लाघते, नाम एषः गर्गगोत्रे समुद्भूतः इति कृत्वा तद् गार्गिकया अस्य श्लाघना अत्र क्रियमाणा वर्तते इति भावः। सम्यक्। कथयति अग्रे व्याख्याता। कठिकया श्लाघते इति च चरणादुदाहार्यम्। शाखाध्येतृवाचकः शब्दः कठ खलु, ततः काठिकया श्लाघते। तत्र काठिका इति शब्दः सिद्धः भवति। कठशब्दात् ऊञ् अकादेशः, आदिवृद्धिः। काठ अक, ठकारोत्तरवर्तिनः अकारस्य लोपः। काठ अक, काठक इत्वं, टापि सति इत्वं, काठिका तया श्लाघते इति तत्र तदेव चरणवाचिनः इदमुदाहरणं भवति इति उक्तम्। अत्र तु न दत्तम्, अत्र एकमेव उदाहरणं दृश्यते मूले। अग्रे कथयति गार्ग्यत्वेन विकथते, कत्थश्लाघायाम् इति सूत्रम् इति धातुः वर्तते खलु, वि उपसर्गपूर्वकत्वात् तत्र श्लाघार्थः गृहीतः वर्तते। अग्रे कथयति गार्गिकया अत्याकुरुते इति। एवं खलु। तर्हि अत्र आदौ तु प्रत्ययः, नाम यः प्रत्ययः अत्र गार्ग्यशब्दात् पूर्वं विहितः सः भावार्थे कर्मार्थे च विधीयते। गार्ग्यस्य भावः कर्म वा गार्गिका, एवं खलु। परन्तु अत्र अन्योपि अर्थः भवति।
नाम तत्र वुञ् सति श्लाघः अत्याकार अपि तदवेदार्थाः अपि तत्र अन्तर्भवन्ति इति भावः। सम्यक् अग्रे कथयति अत एव तत्र उपरि उक्तं खलु तदवेतः ते गोत्रचरणयोः भावकर्मणि प्राप्तः इति उक्तम्। अग्रे कथयति गर्गिकया अत्याकुरुते इति। परन्तु ततः पूर्वं व्याख्याता किञ्चित् कथयन्नस्ति अत्र श्लाघादयः पदान्तरोपात्ताः एव प्रत्ययार्थान्वयिनः न तु प्रत्ययवाच्याः इति बोध्यम् इति। नाम श्लाघादयः पदान्तरोपात्ताः नाम श्लाघादयः ये तत्र श्लाघादयः ये वर्तन्ते अर्थाः ते पदान्तरोपात्ताः नाम पदान्तरैः अत्र गृहीताः वर्तन्ते। पदान्तरोपात्ताः एव प्रत्ययार्थान्वयिनः नाम प्रत्ययार्थे सम्बन्धं भजन्ते अन्वयं भजन्ते इति भावः। प्रत्ययस्य अर्थस्तु भावार्थः कर्मार्थः इति आशयः। न तु प्रत्ययवाच्याः इति बोध्यं। प्रत्ययवाच्याः एते श्लाघादयः अर्थाः न सन्ति एवं खलु। नाम गर्गस्य भावः कर्म वा गार्गिका, परन्तु तत्र तदेव पदान्तरोपात्ताः प्रत्ययार्थान्वयिनः प्रत्ययार्थे अन्वयं सम्बन्धं च प्राप्नुवन्ति एते श्लाघादयः अर्थाः इति भावः। सम्यक् एवमेव तत्र गार्गिकया अत्याकुरुते तत्र अत्याकारः इत्यस्य अधिक्षेपः इति अर्थः दृष्टः एव नाम अपमानं करोति। अपि च गार्गिकाम् अवेतः इति गर्गगोत्रस्य स्वभावम् अथवा कर्म वा प्राप्तः यः तस्य अवगमनं करोति अथवा तं जानाति यः सः गार्गिकाम् अवेतः भवति इति भावः इति इमानि उदाहरणानि अत्र साधितानि वर्तन्ते। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रम् अस्य प्रकरणस्य पठामः। तच्च भवति एवं होत्राभ्यश्चः इति। सूत्रे द्वे पदे स्तः होत्राभ्यः इत्येकं छः इति च अपरम्। होत्राभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं पदं भवति। छः इति प्रथमान्तं पदं भवति। प्रकृते तत्र तस्य भावस्त्वतलौ इत्यस्मात् सूत्रात् तस्य भावः इत्यनुवर्तते। गुणवचनब्राह्मणादिभ्यः कर्मणि च इत्यस्मात् सूत्रात् कर्मणि इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येते च अत्र अनुवर्तन्ते। सम्यक्। ततः प्रकृते सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति ऋत्विग्वाचीति। मूले पश्यन्तु होत्रा शब्दो ऋत्विग्वाची स्त्रीलिङ्गः नाम होत्रा इति शब्दः यः वर्तते सः ऋत्विग्वाची वर्तते अपि च स्त्रीलिङ्गः वर्तते स्त्रीलिङ्गे च सः वर्तते। कथयति अग्रे याज्ञिकप्रसिद्धेरिति भावः नाम तथा याज्ञिकप्रसिद्धिः वर्तते अतः तस्य स्त्रीलिङ्गत्वेन एव अत्र परिगणनं भवति ग्रहणं क्रियते इति भावः। सम्यक्। ततः कथयति ऋत्विग्विशेषवाचिभ्यः नाम सूत्रार्थं कथयन्नस्ति ऋत्विग्विशेषवाचिभ्यः षष्ठ्यन्त्येभ्यः छः स्यात् भावकर्मणोरित्यर्थः नाम छ प्रत्ययो भवति कयोः अर्थयोः भावार्थे कर्मार्थे च इति एवं खलु। इति तु सूत्रार्थः वर्तते। उदाहरणं दीयते तत्र परन्तु ततः पूर्वम् अन्यदपि कथयन्नस्ति बहुवचनाद् विशेषग्रहणं बहुवचनग्रहणम् अत्र होत्राभ्यः इत्येवं रीत्या अत्र बहुवचनं कृतं वर्तते खलु। तस्मादत्र विशेषग्रहणं नाम होत्रा शब्द ऋत्विग्विशेषवाचिशब्दाः ये वर्तन्ते तेषामेव अत्र ग्रहणं भवति। स्वरूपपरस्य ग्रहणं न भवति। यदि केवल होतृशब्दः एव अत्र अपेक्षितः भवति स्म तर्हि बहुवचनस्य तु प्रयोगस्य तत्र अपेक्षा एव न भवति स्म। अतः
होत्रार्थकाः ये शब्दाः वर्तन्ते तादृशाः अर्थाः अत्र गृह्यन्ते इति भावः। सम्यक् उदाह्रियते। अच्छावाकस्य भावः कर्म वा अच्छावाकीयम् इति। अच्छावाकः इति ऋत्विगविशेषः, तस्य भावः कर्म वा अच्छावाकीयं। तर्हि अच्छावाक इत्यस्मात् शब्दात् छप् प्रत्ययः, तस्य ईयादेशः अच्छावाक ईय ककारोत्तरवचनः अकारस्य च तत्र लोपः भवति। अच्छावाक् ईय अच्छावाकीय एवं खलु। सु अं पूर्वरूपं च विधाय अच्छावाकीयम् इति रूपं तत्र सिद्धं भवति। सम्यक्। मैत्रावरुणीयम् इति अग्रिमः प्रयोगः दृश्यते। मैत्रावरुणस्य भावः कर्म वा एवं रीत्या विग्रहः कर्तव्यः। मैत्रावरुण इत्यस्मात् शब्दात् छप् प्रत्ययः ईयादेशः मैत्रावरुण ईय मैत्रावरुण अलोपः यस्य चैतन्येन मैत्रावरुण ईय मैत्रावरुणीय सु अं पूर्वरूपं मैत्रावरुणीयम् इति रूपं च सिद्धं भवति। समीचीनम्। अग्रे कथयति आचत्वात् इति त्वतलोरपि सर्वत्र समावेशः बोध्यः। नाम इतः पूर्वं यानि यानि रूपाणि अस्माभिः साधितानि तत्र त्वतलोः अपि अत्र समावेशः बोध्यः। अतः अच्छावाकत्वम् अच्छावाकता मैत्रावरुणत्वं मैत्रावरुणता इत्यादीनि अपि रूपाणि अत्र ज्ञेयानि इति भावः। सम्यक्। अग्रे कथयति आम् अस्य प्रकरणस्य अन्तिमं सूत्रम् इदानीं पठामः। तद्वर्तते एवं ब्रह्मणस्त्वः इति। सम्यक्। तत्र सूत्रे द्वे पदे स्तः ब्रह्मणः। ब्रह्मन् इति शब्दस्य पञ्चमी विभक्तेः एकवचनान्तम् इदं रूपं भवति। त्वः त्वः इति प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र नाम प्रकृतसूत्रं प्रति होत्राभ्यर्थः इत्यस्मात् सूत्रात् तत्र होत्रा इति शब्दः एकवचनत्वेन विपरिणामं समवाप्य अत्र अनुवर्तते। तत्र पश्यन्तु कथयति व्याख्याता होत्राभ्यः इति अनुवृत्तम् एकवचनेन विपरिणम्यते। सम्यक्। अपि च प्रकृते तस्य भावस्त्वदलु इत्यस्मात् सूत्रात् तस्य भावः इत्यनुवर्तते। गुणवचनं ब्राह्मणादिभ्यः कर्मणि च इत्यस्मात् सूत्रात् कर्मणि इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। ततः कथयति किम् होत्रावाचिन इति। सम्यक्। मूले पश्यन्तु होत्रा शब्दः ऋत्विग्वाची स्त्रीलिङ्गः इति। होत्रा शब्दः यः वर्तते सः नैव होत्रावाचिनः मूले पश्यन्तु सूत्रार्थं मया अहं भ्रमवशात् गतसूत्रं प्रति गतवान्। मूले पश्यन्तु मूले ब्रह्मणस्त्व इत्यत्र होत्रावाचिनः ब्रह्मन् शब्दात् त्वः स्यात् इति। होत्रावाची यः ब्रह्मन् शब्दः वर्तते तस्मात् शब्दात् नाम ब्रह्मन् इति शब्दः अपि होत्रावाचकः वर्तते। तस्मात् शब्दात् त्व इति प्रत्ययः भवति। तस्य भावः तस्य कर्म इत्यस्मिन् अर्थे कथयति व्याख्याता ऋत्विग् वाचिन इत्यर्थः। अग्रे कथयति ननु ब्रह्मणः इत्येवास्तु ननु ब्रह्मणः न इत्येवास्तु। तत्र मूले उदाहरणमादौ साधयामः वयं। किमस्ति उदाहरणं ब्रह्मत्वं कथयति छस्यापवादः नाम छस्य अपवादः अयं प्रत्ययः वर्तते। ब्रह्मत्वम् इति रूपं तत्र सिद्धं भवति। ब्रह्मणः भावः कर्म वा इत्यस्मिन् अर्थे ब्रह्मन् इत्यस्मात् शब्दात् त्वप्रत्ययः भवति। ततः त्वप्रत्यये परतः तत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति। ब्रह्मत्व सु अं पूर्वरूपं च विधाय ब्रह्मत्वम् इति रूपं तत्र सिद्धं भवति। सम्यक्। ततश्च अग्रे कथयति ननु
ब्रह्मणः ब्रह्मणः नेत्येव अस्तु, नाम ब्रह्मणः न एवं रीत्या सूत्रं भवतु। छ इत्यस्य निषेधः खलु कर्तव्यः। कथयति अग्रे, ब्रह्मणः छो न इत्यर्थलाभे सति छे निषिद्धे आचत्वात् इत्यधिकारात् होत्राभ्यश्चः इत्येव भावकर्मणोः त्वप्रत्ययः सिद्ध्यति इत्यत आह। तस्य भावस्त्वतलौ इति पूर्वं त्व इति उक्तं वर्तते खलु, नाम ब्रह्मणः न इति एव यदि क्रियेत तर्हि छे निषिद्धे, नाम छ प्रत्ययस्य तु निषेधः भविष्यति। कथयति अग्रे, आचत्वात् इति अधिकारात्, नाम इति अधिकारवशात् होत्राभ्यश्चः इत्येव भावकर्मणोः त्वप्रत्ययः सिद्ध्यति। नाम होत्राभ्यश्चः इत्यतः होत्रा इत्यस्य ग्रहणात् ब्रह्मणः न इति यदि आरम्भं कुर्मः, ब्रह्मन् शब्दात् तु छ प्रत्ययः न, परन्तु यः त्वप्रत्ययः आगच्छन्नस्ति सः प्रत्ययः तु विधातुं शक्यते एव खलु। तर्हि ब्रह्मणस्त्वः इति पार्थक्येन वक्तव्यस्य अपेक्षा का, ब्रह्मणः न इत्येव उच्यतां छ प्रत्ययस्य बाधार्थं पूर्वं तत्र त्व इत्यस्य यः अधिकारः अस्ति एव तस्य भावस्त्वतलु इत्यत्र पठितस्य त्व इत्यस्य तस्य प्रवृत्तिः अत्र भविष्यत्येव। इत्यतः नेति वाच्यं, मूले पश्यन्तु, नेति वाच्ये नाम ब्रह्मणः न इति सूत्रे वाच्ये इत्यर्थः। तु वाच्ये त्ववचनं नाम त्व इत्यस्य वचनं, त्वस्य वचनं त्ववचनं, त्व इत्यस्य वचनं तलोबाधनार्थं। तल् न प्रवर्तेत, केवलः त्व एव प्रवर्तेत, तदर्थं। कथयति अग्रे, अधिकारवशात् होत्राभ्यः इति भावकर्मणोः प्राप्तस्य त्वलो निवृत्त्यर्थम् इत्यर्थः। नाम यथा त्व इत्यस्य अनुवर्तनम् आगच्छेत् तद्वत् तलः अपि अनुवर्तनं खलु भवेत्, अतः तल् प्रत्ययः अपि स्यात्, तेन ब्रह्मता इति अनिष्टं रूपं स्यात्। रूपं तु ब्रह्मत्वम् इत्येव अपेक्षितम्। अतः तस्य बाधः भवतु एतदर्थं त्वप्रत्ययः अत्र विशेषेण उक्तः। कथयति अग्रे, एतेन तस्य भावस्त्वतलौ इत्यनेन ब्रह्मणः कर्मणि त्वस्य अप्राप्तेः तदर्थं त्वप्रत्ययविधानमिति शङ्क्यम् इति। नाम एतेन विधानेन तस्य भावस्थलौ इति तस्य भावस्त्वतलौ इत्यनेन ब्रह्मणः कर्मणि त्वस्य अप्राप्तेः, नाम त्वप्रत्ययः अप्राप्तः भवति, तदर्थं त्वप्रत्ययविधानम्। अतः त्वप्रत्ययविधानं त्वप्रत्ययः न प्राप्यमाणः आसीत् तदर्थम् इति न शङ्कनीयम्। अयं त्वप्रत्ययारम्भस्तु तलः बाधनाय भवत् अस्ति, नाम केवलत्वस्य एव निषेधाय च वर्तते इति भावः। अग्रे उच्यते, नापि ब्रह्मणः न इत्युक्ते पूर्वसूत्रविहितानां, ब्रह्मणः न इति यदि कथयामः तर्हि पूर्वसूत्रविहितानां त्वतच्छानां, नाम त्वप्रत्ययः क्षन्तव्यः, त्वतल्छानां नाम त्वप्रत्ययस्य तल्प्रत्ययस्य छप्रत्ययस्य च निषेधः स्यादित्यपि शङ्क्यम्। ब्रह्मणः न इति यदि कथयामः, ब्रह्मणो न इत्युक्ते पूर्वसूत्रविहितानां त्वतल्छानां निषेधः, नाम त्वतल्छानां निषेधः एव भविष्यति इत्यपि न शङ्कनीयम्। कथयति, शब्दोपात्तस्य छस्य एव विधानात्। शब्दोपात्तस्य नाम तत्र शब्देन गृहीतस्य ब्रह्मन् शब्दस्य छस्य एव तत्र विधानात्, अथवा तत्र तत्र विहिताः ये शब्दाः वर्तन्ते तेभ्यः छ प्रत्ययस्य क्षन्तव्यः, छस्य एव निषेधः, विधानात् इति न निषेधः, शब्दोपात्तस्य छस्य एव निषेधात्। नाम प्रकृते ब्रह्मणो न इति यदि वदेम तर्हि तत्र केवलस्य होत्राभ्यश्च इति गतसूत्रेण यः छ प्रत्ययः विहितः वर्तते तस्य एव छस्य निषेधः स्यात्, न तु त्वतलोः उभयोरपि निषेधः स्यात्। केवलस्य त्व इत्यस्य एव निषेधः छ इत्यस्य एव निषेधः तत्र भविष्यति। ततः पूर्वं तत्र त्व इति विधेयश्चेत् तलपि आगमिष्यति, अतः तस्य बाधनाय अत्र त्वप्रत्ययः आरब्धः वर्तते इति भावः। कथयति, अत्र होत्रा ग्रहणानुवृत्तेः प्रयोजनमाह ब्राह्मणपर्यायादिति। मूले पश्यन्तु, ब्राह्मणपर्यायात् ब्रह्मन् शब्दात् तु त्वतलौ। सम्यक्,
होत्रावाचकः यः शब्दः वर्तते ब्रह्मन्, तस्मादेव तत्र त्वप्रत्ययः। यस्तु ब्राह्मणवाचकः अथवा ब्राह्मणपर्यायः शब्दः ब्रह्मन् इति वर्तते, तस्मात् तु त्वतलौ उभौ अपि भवतः तत्र ब्रह्मणः भावः ब्रह्मत्वम् इत्यपि भवति, ब्रह्मणः भावः ब्रह्मता इत्यपि भवति इति भावः। कथयति इति तद्धितेषु भावकर्माधिकारः, मूले च कथयति इति तद्धितेषु भावकर्माधिकारप्रकरणम् इत्येवं च तत्र तद्धितेषु भावकर्मार्थप्रकरणस्यास्य अन्तिमः एषः षष्ठः पाठः सम्पन्नतां गतः। अग्रिमप्रकरणमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्य तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।